वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भक्तकण्डे मेरोः अश्विन्नवर्तमाने व्यवहारके चान्द्रमानेन प्रभवादिसत्यसंवत्सराणां मध्ये श्री क्रोधीनाम संवत्सरे दक्षिणायने वर्ष ऋतु श्रावणमासे शुक्लकृष्णपक्षे तृतीयायां वासरः वासरस्तु बुधवासरस्तायां पूर्वाभाद्रा नक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायां शां शुभतिथौ श्रीभगवदाज्ञाया भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रियेत्यर्थम् श्रीभोग श्रीनिवास समेत श्रीपद्मावती दिव्य श्री चरणारविन्दयोः राजराष्ट्र अभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं सर्वेषां महाजनानां क्षेमश्रेयवीरविजयारोग्य अष्ट ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विलबलपुरुषार्थसिद्ध्यर्थं इष्टकाम्यार्थसिद्ध्यर्थं मनोवाञ्छदाबलपुण्यबलसिद्ध्यर्थं राजद्वारे सर्वकार्यानुकूलसिद्ध्यर्थं श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थं श्रीपद्मावती दिव्यश्रीचरणारविन्दयोः प्रातःकाल कल्याणोत्सवाङ्ग आचार्यमुखेन कारयिष्ये।
तस्मादेव जनाः पुनन्तु मनवो धिया पुनन्तु विश्वायवः जातवेदपवित्रवत् पवित्रेण पुनाहि मां शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतोकमृणो यत्ते पवित्रमर्चिषि अग्ने विदधमन्तरा ब्रह्मदेन पुनीमहे भाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वी स्तनुवो वीतपृष्ठाः तया मदन्तस्सधमाद्येषु वयज्ञस्यामबुधयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातो वादप्राणेने शिरोमयो भोः या वा पृथिवी पैसापयोभिः तदावरी यज्ञे मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्वभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्गसः येन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भतकं रसं सर्वकं सपोतमस्नाति सदिदं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमाने स्वस्य यनेः सुदुघाहि वयस्वतीः ऋषिभिः सम्भतो रसः ब्राह्मणे सुमृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमथामं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्य यनेः सुदुघाहि घटश्च्युतः ऋषिभिः सम्भतो रसः ब्राह्मणे सुमृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा येन सहस्रधारेण पावमान्यः पुनन्तु मा राजापत्यं पवित्रं सतोद्यामकं हिरण्मयं येन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सह मा पुनातो सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातो भूर्भुवस्सुवः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नोऽस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 प्राणाय मे वर्चोदा वर्चसे भवश्व्यानाय मे वर्चोदा वर्चसे भवश्व उदानाय मे वर्चोदा वर्चसे भवश्व वाचे मे वर्चोदा वर्चसे भवश्व तदोदत्वाभ्यां मे वर्चोदा वर्चसे भवश्व श्रोत्राय मे वर्चोदा वर्चसे भवश्व चक्षुर्भ्यां मे वर्चोदसो वर्चसे भवेथाम् आत्मने मे वर्चोदा वर्चसे भवस्सौजसे मे वर्चोदा वर्चसे भवस्वायुषे मे वर्चोदा वर्चसे भवस्व विश्वाभ्यो मे प्रजाभ्यो वर्चोदसो वर्चसे भवेथा कोऽधिकतमोऽधिकस्याशिको नामासि यस्य ते रामामन्महयन्तासो मेनादे दृपामा भूर्भुवस्सस्य प्रजा प्रजया भूयासम् शिवीरो वीरे शपोषपोषैः उदत्यञ्जातवेदथं देवं वाहन्ति केतवाः ऋषे विश्वाय सूर्यं चित्रं देवानामुदकदनेकं चक्षुर्मित्रस्य वरोरस्याग्नेः
आप्राज्यव पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तत्तुडश्च आग्नेन जातुपता आराजे अस्मान् विश्वान् देवयुनान् विद्वान् योऽद्यत्पञ्चहरानमेन भूयश्चान्तेन मा मुक्तिं विधेम अयन्नो अग्निर्वरे वत्कणात्तयमृतप्रयेत प्रभिन्दन् अजं वाच अञ्जयत वाच तत अजग्सत्र अञ्जयतजर्गशान स्वाहा रूपेणावो रूपमभ्यागान्ततो वो विश्ववेदा विभाजत ततस्य प्रथा प्रेता चन्द्रदक्षिणाः विश्वपश्यभ्यन्तरिक्षं यदत्वदस्यैः ब्राह्मणमध्यवेदय पितृमन्तं पैतृमत्यमिषेमाश्रयज्ञसुजातो दक्षिणम् अस्मन्द्रातादेवत्रा गच्छ प्रदाता रमावेश अग्नय अत्वामख्यं वरुणो ददाथोमदत्तमस्यात् आयुद्धात्रयधिपजो मख्यं प्रतिग्रहेत्रे रुद्राय त्वामख्यं वरुणो ददाथोमदत्तमस्यात् प्राणोदात्रयधिपजो मख्यं प्रतिग्रहेत्रे प्रगस्पताय त्वामख्यं वरुणो ददाथोमदत्तमस्यात् त्वद्धात्रयधिपजो मख्यं प्रतिग्रहेत्रे यमाय त्वामख्यं वरुणो ददाथोमदत्तमस्यात् अयोदात्रयधिपजो मख्यं प्रतिग्रहेत्रे ओदात्कामोदात्कामाजादात् कामो दाता कामप्रतिग्रहेता कामयतत्ते तवा काम सदा वो न जामहे समिन्द्र नमनादान सगविस्सग्गसूरभिर्मघवन् सग्गस्वस्त्या सम्ब्रह्मणा देवकृतं यदत्थितं देवानाग्गसमतो यज्ञयानाम् संवर्चत अपजात सन्तनोभिरगन्महिमना सग्गशिवेन त्वष्टा सुतत्र विदधदुराजो नो माट्टतन्वो यद्विलिष्टं धातारादिस्सा विदेदञ्जोषन्तां प्रजापादर्णदीपादेवो अग्निः त्वष्टा विष्णुप्रदया आधग्गररानो यजमानाय द्रवेणं ददातु सुगावो देवाः सदा न अकर्मज आजग्मदग्गसवानं जुषानाः भरामाना वहामाना हवेग्गस्मदत्तवसवसोने याव आवाहवसतो देवदेवाग्गस्तां प्रेरास्वे अग्न्यसदत्ते क्षिवाग्गसप्पपिवाग्गसत्तविश्वेशं घर्मग्गस्वराधिष्ठतानो अयज्ञहित्वा अप्रयतयज्ञ अस्मिन्नग्ने होतारमवृणीमहीः यदागया हृदा कुदातामिट्टा प्रजानन्यज्ञमुपायाहि विद्वान् देवा आगातुमितो गातुमित्वा गातुमेत मनासस्पत इमन्त एव यज्ञस्वाहा पातेधाः यज्ञा यज्ञं गच्छ यज्ञपातिं गच्छ स्वायोनिं गच्छ स्वाहा येषते यज्ञो यज्ञपते सगसोक्तवाकः सर्वा वीरत्तञ्जोरच्च स्वाहा माहिभ्योर्मावृताकुः उरुग्हिराजा वरुणश्चकारसूर्याय पन्थामन्वे तवाउ अपदे पादा प्रतिदातवे करुतापाभक्ता हृदया विदज्यते नमो वरुणायाभिष्टेतो वरुणश्च पासाः अग्निर्णेकमपाविवे शापान्नपात्पदरक्षन्न सूर्यम् दमे समे समिधं यक्षज्ञ प्रदे जक्वाहृतमुच्चारण्यत्स्वाहा समुद्रे ते हृदायं छन्दसन्ध्वा विषन्तोषादेरुतापाः यज्ञस्त्वा यज्ञपदे सोक्तोक्तो नमो वाके विधेमयत्स्वाहा देवी रापयेष भोगभ्यस्तग्ग शुभ्रे तग्ग शुभृतं विभृता देवादो मेषते लोकपरेत वक्षि सञ्चावक्षि अवाभृतनजं वरुणजरुराधनजं पुनः अवादेवेद्देवकृतमेनो जासिषमवमर्तेरमत्यागतं पुरुरावणो देवऋषस्वाहि देवानाङ्गसमिदासि ये जासदशामाच्च गर्भो जरायोनासः यथाजं वायुरेजत यथा समुद्र एजत्ते वाजं दशामाच्च अस्रज्जरायोनासः यस्यास्ते यज्ञयो गर्भो यस्यायो हिरण्यये
अंगान्यक्रोधायश्च तन्मात्रा समाजेतमग्गस्वाहा पुरुधत्मा विशोरोपजिन्दोरं धर्मा हिमानामानञ्जतीराः एकापदे द्विपदे इन्द्रपदे चतुष्पदे मट्टापदे भुवनानप्रदन्ता गस्वाहा मरोतो यस्य यक्षये पाता दिवो विमगतः सशोकोपातमोजनाः महेद्यौ पृथिवे चान इमं यज्ञं मे मक्षताम् वृदान्नो परेमभिः आजघ्रकलशं मक्याद्वा विसन्दन्दवः पुनारोज्जानिवत्तथा न सकस्रं दक्षोरुधा रापयत्वते पुनर्वापि सताध्रीः अव्येकां जियगैरन्ते चन्द्रे ज्योतिदिते सरस्वतिमहि विश्रोति एतादे अग्ने नामानि देवेषु मासुकृतं ब्रूतात् इह हरन्तिरिहरमद्यमिहततिरिगस्वधृति स्वाहा उपसजं धरणं मात्रे धरणो मातरन्धयन् रायत्पोषामस्तासोदीतरत्स्वाहा अगन्मज्योतिरमता भूमदिपं पृथिव्या अद्यारोहाम अभिधामदेवान् सुज्योतिः युवन्तमिन्द्रापर्वतापरोजिधायो न प्रतन्यातपतन्तमिद्दातं वज्रेण तन्तमिद्दातं दूरे दत्तायच्छान् सद्गहानं यदिरज्ज दत्त्वा गद्गदत्रोन्परेदोरविश्वतो धर्मादरविश्वतः भूर्भुवस्सु प्रजा प्रजया भूयासं शिवीरो वीरयश्च पोषपोषैः परमेष्टभिधेत प्रजापातवाचं व्याहृताजामन्दो अच्छेतत्सविता धन्याम् विश्वकर्मादीक्षायां पोषासो मक्रयन्याम् इन्द्रस्य मरुतस्य क्रयायोपोत्थितः असौरपण्यमानो मित्रकृतः विष्णुसपविष्टहोरासन्नो विष्णुनरन्देश प्रोक्यमानः सोमागतो वरुणः सन्ध्यावासन्नः अग्निराग्निद्रयेन्द्रो विर्धने अतर्वोपावर्ह्यमानो विश्वदेवाग्निप्यमानेषु विष्णोराप्रीतपाप्यायमानो यमस्तूयमानो विष्णुः संह्रियमाणः वायुपूजमानः शुक्रपूतः शुक्रक्षीरश्रीर्मन्ते शक्तश्रीः विश्वदेवाच्छामधेशोन्नतोदरो मायोद्यतः रुद्रोहूयमानो वातोऽभ्यावृतो रजक्षा प्रतिज्ञातो भक्षपीतपितरो नाराधकृत साध्यमानः सिन्धोरवभृतायोद्यातः समुद्रोऽप्पवर्ह्यमानः सलिलप्लप्लोतः रजोरोजस्कभितारजाग्रधिवीर्यभिर्विरता मातविट्टा यापत्येते अप्रादेता सगोभिर्विष्टो अघन्वरोणा पूर्वहूतौ देवान् दिवामकन्यग्गततो माद्रवेणमट्टो मनुष्यानन्तरिक्षमकन्यग्गततो माद्रवेणमट्टो पितॄन् पृथिवीमाकन्यग्गततो माद्रवेणमट्टन् कञ्चालोकमकन्यग्गततो मे भद्रमभूत देवासवितप्रसोपयज्ञं प्रसोपेमं बगाय दिव्यो गन्धर्वक्केतपोक्केतन्न पुनाद वाचस्पदर्णो अद्य वाजग्गस्वदद ध्रुवसदं दारुषदं मनःसदं पजामरीहितोषीन्द्रायत्वाजुष्ठं गृह्णां येषतेजोरिन्द्रायत्वाजुष्ठतमम् अप्सुषदन्दागदसदं व्योमसदं पजामरीहितोषीन्द्रायत्वाजुष्ठं गृह्णां येषतेजोरिन्द्रायत्वाजुष्ठतमम् पृथिवीसदं त्वान्तरिक्षसदं दिविसदं देवसदं नाकसदं पजामरीहितोषीन्द्रायत्वाजुष्ठं गृह्णां येषतेजोरिन्द्रायत्वाजुष्ठतमम् अपाङ्गरसमुद्राय सग्गसूर्ये सन्दग्गसमाहितम् अपाङ्गरसश्चयोरसस्तम्भो गृह्णां युत्तमम् पजामरीहितोषीन्द्रायत्वाजुष्ठं गृह्णां येषतेजोरिन्द्रायत्वाजुष्ठतमम् ग्रहा ऊर्जाहुतयो व्यन्तो विप्रायमति तेषां विषप्रजानां वोहमिषमोर्जग्गसमग्रभम् पजामरीहितोषीन्द्रायत्वाजुष्ठं गृह्णां येषतेजोरिन्द्रायत्वाजुष्ठतमम् सम्प्रदत्तसम्मा भद्रेण वृन्द विप्रदत्तविमा पापेन वृन्द
इन्द्रश्च वज्रो शिवादशास्त्वजाजं वाजग्गसेद वाजस्य न प्राथवे मातरं महेमते तन्नामवचदकरामहे यस्यामिदं विश्वं भुवानमावेदतस्यान्नो देवस्याविता धर्मादाविडगे देवीरापो अपान्नपाद्यो बाहुर्मिप्रतोर्तिः अपन्मान्वाददात्तेनाजं वाजग्गसेद अप्स्वन्तरमतां सभेषजमपामुतप्रदत्तिभिः अस्वाभवादवाजिनाः पातो वावो मनो वा गन्धर्वाः सप्तविज्ञासतिः ते अग्रे स्वामजं जग्गते अस्मिन् जपमादादुः वातारग्ग आभववाजन्युज्यमानयन्द्रस्य वदक्षेरश्रयैधि जन्तमृतो वित्तवे ददाते त्वट्टापत्तवं ददतु यवो यस्ते वाजन्निहितो गुहायस्य न परिहितो अचारच्चवाते तेन नो वाजन् बलवान् बलेन वाजयत्ते यदितमाने च पारयिष्णुः आजेनो वाजयतो वाजग्ग सरिष्यन्ताः बृहस्पतेर्भागमवाजग्रत देवस्य वजग्गता वितुस्तवे तद्दतावतः बृहस्पतेरुत्तमं नागग्गरुगेमेन्द्रश्चोत्तमं नागग्गरुगेम देवस्य वजग्गता वितुस्तवे तद्दतावतः बृहस्पतेरुत्तमं नागमरुगामेन्द्रश्चोत्तमं नागमरुगाम बृहस्पते वाचं जय बृहस्पताये वाचं वदत बृहस्पतिं वाचं जापयत इन्द्रवाचं जयेन्द्राय वाचं वदत इन्द्रं वाचं जापयत एषावत्ता दत्ता संवागा भूतजया बृहस्पतिं वाचमजे जपत अजे जपत बृहस्पतिं वाचं वनस्पतयो विमच्छद्वं देवस्य वजग्गता वितुस्तवे दत्तदावतः बृहस्पतिर्वाजयतो वाचं जयत्मा वाजेनो वाचं दयताध्वानस्कभ्रन्ताः योजानामिमानाः काष्ठां गच्छत एषस्य वाजे क्षेपणन्तोरन्नदग्रीवाजां बद्धो आपि दक्ष आसने कथं दधिग्रानो सन्तवे त्वत्पदामङ्गां गच्छन् वापणे पनत उतस्मास्य द्रवादत्वरन्नतः पर्णन्नवेरणो वादिप्रगब्धिनाः सेनस्य वध्रजातो अङ्कसम्परे दधिग्रावणस्वकोर्जादरिद्रतः तन्नो भवन्तु वाजिनो अवेणुदेवतामितद्रावस्वर्गाः जम्भयन्तोऽयं मृगङ्गरक्षाङ्गतनं यत्त्वञ्जोजवन्नमेवाः तेनो अर्वन्तो अवनस्तुतो हवं विश्वे शृण्वन्तु वाजिनो अमितद्रावः सकस्रतामे दधादाय वत्मनामहो येतनङ्गतमितेषो जभ्रिरे वाचे वाते पदवाजिनो नोदनेषविप्रा अमृतारदज्ञाः अस्य मध्यप्यपदमादयद्धं तृप्तायादपतिवृद्धेवजानेः आमावाजस्य प्रथवो जागम्याते मेऽद्यावापतिवे विस्तरोपे आमागन्तं पितरा मातरा युवमामा सोमो अमृतत्वाजागम्यात् वाजेनो वाजयतो वाजग्गसर्वाग्गसाः वाजेनो वाजयतो वाजग्गसर्वाग्गसाः बृहस्पतेर्भागमवाजग्गतनमृजानाः आपय स्वाहा स्वापय स्वाहा पिजाय स्वाहा कदावे स्वाहा वसावे स्वाहा अर्पदाय स्वाहा अन्ये मुद्दाय स्वाहा मुद्दाय वेदङ्गधनाय स्वाहा वेदङ्गधनाञ्जायनाय स्वाहाञ्जाय भुवनाय स्वाहा भुवानसपदाय स्वाहा देवतय स्वाहा आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां गस्त्रोत्रं यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां जायय गच्छोरोह वा प्रजापदे प्रजा भूमत्सद्देवाकन्मामृता भूमान् अस्मै वास्मिन् रजमस्मै तन्नमतकृतोः अस्मै वत्याग्गदन्तवः नमो मात्रे पृथिव्यायन्ते राज्यन्तादियमानः ध्रुवो च धरणकृष्ये क्षेमाय रय्ये पोषाय वाजस्येमं प्रातपञ्चो शुभेऽग्रेसो मङ्गराजा नमोषाधीष्वप्सो ता अस्मभ्यं मधुमतिर्भवन्तु वयग्राष्ट्रे जागृयाम पुरोहिताः वाजस्येतं प्रातपा बाभूवे मा च विश्वाभुवानानि सर्वताः
सने मिराजपरेयाति विद्वान् भयं पुष्टिं वर्धयामानो अस्मे वाजश्चेमां प्रातवश्रय दिवामिमाज विश्वा भुवानानि सम्राट् अदिच्छन्दन्दावयति प्रजानन् सनो रयज्ञ सर्वाभिरन्यच्छतु अग्ने अच्छावदेहन प्रदेरस्सुमना भव प्रणो यज्जगज्वजित्वङ्ग यदा नदासि सोमग्गराजानवपाधेऽग्निमन्वारावामहे आदित्यं विष्णङ्ग सूर्यं ब्रह्माणं च बृहस्पतिं प्रणो यज्जत्वर्यमा प्रभूषा प्रदरद्वति प्रवाग्देवी ददतु नः अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णङ्ग दरद्वति गदभितारं च वाजिनम् देवज्जत्वादभितप्रातवेज्जरार्बाहुभ्यां भोष्टास्ताभ्याम् सरस्वत्यै वाचो जन्तुर्यतुर्यं ददामि बृहस्पतिर्द्वाधाम्राज्येनाभिषिञ्जामि अग्निरेका अक्षरेण प्राणमुदादयत्तमुञ्जेषमश्विनोऽद्वक्षरेण द्विपदो मनुष्यानुदादयतां तानुज्येषम् वेष्टोऽत्रक्षरेण त्रीणिमान् लोकानुदादयत्तानुज्येषग्गसो मच्युतो रक्षरञ्चतुष्पदः पशोनुदादयत्तानुज्येषम् पूषा पञ्चाक्षरेण पञ्चारतोऽनुदादयत्तानुज्येषग्गसवितादलक्षरेण तल्पतोऽनुदादयत्तानुज्येषम् मरुतः सप्ताक्षरेण सप्तग्राम्यान् पशोनुदादयत्तानुज्येषम् बृहस्पतिरष्टाक्षरेण गायत्रीमुदादयत्तामुज्येषम् मित्रो नवाक्षरेण त्रवतगत्तमुदादयत्तमुज्येषम् वरुणो दशाक्षरेण विराजमुदादयत्तामुज्येषम् इन्द्र एकादशाक्षरेण त्रट्टवमुदादयत्तामुज्येषम् विश्वे देवा द्वादशाक्षरेण जगादेमुदादयग्गस्तामुज्येषम् वधावत्रयो दशाक्षरेण त्रयोदशगत्तमुदादयग्गस्तमुज्येषग्गरुद्रा चतुर्दशाक्षरेण चतुर्दशगत्तमुदादयग्गस्तमुज्येषम् आदित्या पञ्चादशाक्षरेण पञ्चदशगत्तमुदादयग्गस्तमुज्येषमतेजोलादाक्षरेण तोळदगत्तमुदादयत्तमुज्येषम् प्रजापतिः सप्तदशाक्षरेण सप्तदशगत्तमुदादयत्तमुज्येषम् एष ते नृते भागस्तञ्जोषस्य स्वाहा अग्निने अत्रेभ्यो देवेभ्यः पुरस्तद्भ्यः स्वाहा आयमने अत्रेभ्यो देवेभ्यो दक्षिणसद्भ्यः स्वाहा विश्वदेवनेत्रेभ्यो देवेभ्यः पश्चात्सद्भ्यः स्वाहा मित्रावरुणने अत्रेभ्यो वामरुण्ये अत्रेभ्यो वा देवेभ्यः उत्तरसद्भ्यः स्वाहा सोमानेत्रेभ्यो देवेभ्यः उपरिसद्भ्यो दवस्वद्भ्यः स्वाहा ये देवाग्निने अत्र पुरसदस्तेभ्यः स्वाहा ये देवायमने अत्र दक्षिणसदस्तेभ्यः स्वाहा ये देवा विश्वदेवनेत्र पश्चात्तदस्तेभ्यः स्वाहा ये देवा मित्रावरुणनेत्र वामरुण्यनेत्र पुरसदस्तेभ्यः स्वाहा ये देवाः सोमानेत्र उपरिसदोदवस्वन्दस्तेभ्यः स्वाहा अग्नेतगस्वप्रदाना अभिमातेरपस्य दुष्टरस्तरन्नरातेर्वच्छोदायज्ञवासि देवज्जत्वादवेदोभ्रातवेश्वरोर्बाहुभ्यां पोष्टोहस्ताभ्याम् उपाग्रसोर्वीर्येण जगोमि हतग्रक्षस्वाहा रक्षाशान्तावधायावादिष्मरक्षो मुष्यत्वावधायामुमावदिष्म विषाणोद्वाज्यस्य वेतुस्वाहा अपो देवी मधुमतेरगभ्यन्नोर्जस्वते राजस्वस्थितानाः आभिर्मित्रावरुणाभ्यसन्धन्याभिरिन्द्रमनाय नत्यरातेः
नाम धातुः आधिपत्य इत्याधिपत्ये आयुः मेधाः रूपम् असि वर्णः नाम बृहस्पतेः आधिपत्य इत्याधिपत्ये प्रजामिति प्रजां मेधाः ऋतम् असि सत्यं नाम इन्द्रस्य आधिपत्य इत्याधिपत्ये क्षत्रं मेधाः भूतम् असि भव्यं नाम पितॄणाम् आधिपत्य इत्याधिपत्ये अपाम् ओषधीनां गर्भं दाः ऋतस्य त्वा व्योमन इति विभोमने ऋतस्य त्वा विभोमन इति विभोमने ऋतस्य त्वा विधर्मण इति विधर्मणे ऋतस्य त्वा सत्याय ऋतस्य त्वा ज्योतिषे प्रजापतिरिति प्रजापतिः विराजमिति विराजम् अपश्यत् तया भूतं च भव्यं च असृजता तां ऋषिभ्य इत्यऋषिभ्यः स्थिरः अदधात् तां जमदग्निः तपसा अपश्यत् तया वै सह वृष्णेन कामान् असृजता तत् वृष्णीनां वृष्णित्वमिति वृष्णित्वं यत् वृष्णयः गृह्यन्ते वृष्णेन एव तैः कामान् यजमानः अवेति रुन्धे वायुः असि प्राण इति प्राणः नाम इति आह प्राणापानाविति प्राण अपानौ एव अवेति रुन्धे चक्षुः असि श्रोत्रं नाम इति आह आयुः एव अवेति रुन्धे रूपम् असि वर्णः नाम इति आह प्रजामिति प्रजाम् एव अवेति रुन्धे ऋतम् असि सत्यं नाम इन्द्रस्य आधिपत्य इत्याधिपत्ये क्षत्रं ऋतम् असि सत्यं नाम इति आह क्षत्रम् एव अवेति रुन्धे भूतम् असि भव्यं नाम इति आह पशवः वै अपाम् ओषधीनां गर्भः पशून् एव अवेति रुन्धे एतावत् वै पुरुषं परितः तद् एव अवेति रुन्धे ऋतस्य त्वा व्योमन इति विवोमने इति आह इयं वै ऋतस्य व्योमेति विवोमा इमाम् एव अभीति जयति ऋतस्य त्वा विभोमन इति विभोमने इति आह अन्तरिक्षं वै ऋतस्य विभोमेति विभोमा अन्तरिक्षम् एव अभीति जयति ऋतस्य त्वा विधर्मण इति विधर्मणे इति आह यौः वै ऋतस्य विधर्मेति विधर्म दिवम् एव अभीति जयति ऋतस्य त्वा सत्याय इति आह दिशः वै ऋतस्य सत्यं दिशः एव अभीति जयति ऋतस्य त्वा ज्योतिषे इति आह सुवर्ग इति सुवहागः वै लोकः ऋतस्य ज्योतिः स्वर्गमिति सुवहागम् एव लोकम् अभीति जयति एतावन्तः वै देवलोका इति देवलोकाः तान् एव अभीति जयति दशासमिति पद्यन्ते दशा अक्षरेति दशा अक्षराः विराडिति विराट् अन्नं विराडिति विराट् विराजीति विराज एव अन्नाद्य इत्यन्नाद्ये प्रतीति तिष्ठन्ति एवाह वै यत् यज्ञेन न अवारुन्धतेत्यवा अरुन्धता तत् परैः अवेति अरुन्धता तत् पराणां परत्वमिति परत्वं यत् परे गृह्यन्ते यत् एव यज्ञेन न अवरुन्ध इत्यवरुन्धे तस्य अवरुद्ध्या इत्यवरुद्ध्यै यं प्रथमं गृह्णाति इमं एव तेन लोकम् अभीति जयति यं द्वितीयम् अन्तरिक्षम् तेन यं तृतीयम् अमुम् एव तेन लोकम् अभीति जयति यद् एते गृह्यन्ते येषां लोकानाम् अभिजित्या इत्यभिजित्यै देवाः वै यत् यज्ञेन न अवरुन्धतेत्यवा अरुन्धता तत् परैः अवेति अरुन्धता तत् पराणां परत्वमिति परत्वं यत् परे गृह्यन्ते यत् यज्ञेन न अवरुन्ध इत्यवरुन्धे तस्य अवरुद्ध्या इत्यवरुद्ध्यै यं प्रथमं गृह्णाति इमम् एव तेन लोकम् अभीति जयति यं द्वितीयम् अन्तरिक्षं तेन यं तृतीयम् अमुम् एव तेन लोकम् अभीति जयति यत् एते गृह्यन्ते येषां लोकानाम्
अभिजित्या इत्यभिजित्यै उत्तरेष्विच्युतरेषु अहस्वित्यः सो अमुतः अर्वाञ्चः गृह्यन्ते अभिजित्येत्यभिजित्या एव इमान् लोकान् पुनः इमं लोकम् प्रत्यवरोहन्तीति प्रति अवरोहन्ति यत् पूर्वेषु अहस्वित्यः सो इतः परा अञ्चः गृह्यन्ते तस्मात् इतः परा अञ्चः इमे लोकाः यत् उत्तरेष्विच्युतरेषु अहस्वित्यः सो अमुतः अर्वाञ्चः गृह्यन्ते तस्मात् अमुतः अर्वाञ्चः इमे लोकाः तस्मात् अयातयां नयितयातायां महालोकान् मनुष्याः उपेति जीवन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् अभ्यैत्यद्भ्यः ओषधयः समिति भवन्ति ओषधयः मनुष्याणाम् अन्नं प्रजापतिमिति प्रजापतिं प्रजा इति प्रजाः अनुप्रेति जायन्ते इति परान् अन्विति इति ब्रूयात् यद् गृह्णाति अभ्यैत्यद्भ्यः त्वा ओषधीभ्य इत्यौषधीभ्यः गृह्णामि इति तस्मात् अभ्यैत्यद्भ्यः ओषधयः समिति भवन्ति यद् गृह्णाति ओषधीभ्य इत्यौषधीभ्यः त्वा प्रजाभ्य इति प्रजाभ्यः गृह्णामि इति तस्मात् ओषधयः मनुष्याणाम् अन्नं यत् गृह्णाति प्रजाभ्य इति प्रजाभ्यः त्वा प्रजापतय इति प्रजापतये गृह्णामि इति तस्मात् प्रजापतिमिति प्रजापतिं प्रजा इति प्रजाः अनुप्रेति जायन्ते प्रजापतिरिति प्रजापतिः देवासुरान् इति देवा असुरान् असृजता तद् अन्विति यज्ञः असृजता यज्ञं छन्दागंसे ते विश्वञ्चः वीति अक्रामन् सः असुरान् अन्विति यज्ञः अपेति अक्रामत् यज्ञं छन्दागंसि ते देवाः अमन्यन्त अमीति वै इदम् अभूवन् यत् वयं स्मः इति ते प्रजापतिमिति प्रजापतिम् उपेति अधावन् सः अब्रवीत् प्रजापतिरिति प्रजापतिः छन्दसां वीर्यम् आदायेत्या आदाय तत् वः प्रेति दास्यामि इति सः छन्दसां वीर्यम् आदायेत्या आदाय तत् येभ्यः प्रेति अयच्छते तत् अन्विति छन्दागंसि अपेति अक्रामन् छन्दागंसि यज्ञः ततः देवाः अभवन् परेति असुराः यः एवं छन्दसां वीर्यं वेदायेति श्रावय अस्तु श्रौषट् यजाये यजामहे वषट्कार इति वषट्कारः भवति आत्मना परेति अस्य भ्रातृव्यः भवति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मै काम् अध्वर्युः येति श्रावयति इति छन्दसां वीर्याय इति ब्रूयात् एतत् वै छन्दसां वीर्यं येति श्रावय अस्तु श्रौषट् यजाये यजामहे वषट्कार इति वषट्कारः यः एवं वेद स वीर्यैरिति सा वीर्यैः एव छन्दोभिरिति छन्दःभिः अर्चति यत् किं च अर्चति यत् इन्द्रः वृत्रम् अहन् अमेध्यं तत् यत् यतीन् अपावपदित्यप अवपत् अमेध्यं तत् अथ कस्मात् ऐन्द्रः यज्ञः येति सग्स्थातोरिति संस्थातोः इति आहुः इन्द्रस्य वै एषा यज्ञया तनूः यत् यज्ञः तां एव तत् यजन्ति यः एवं वेद उवेति येनं यज्ञः नमति आयुर्दा इत्यायुहुदाः अग्ने हविषः जुषाणः घृतप्रतीक इति घृतप्रतीकः घृतयोनिरिति घृतयोनिः येधि घृतं पीत्वा मधुचारो गव्यं पिता इव पुत्रम् अभीति रक्षतात् इमं येति वृच्यते वै एतद् यजमानः अग्निभ्यामित्यग्निभ्यां यत् येनयोः श्रुतं कृत्येति श्रुतं कृत्य अथ अन्यत्र अववृथमित्यववृथम् अवैतीत्यवायेति आयुर्दा इत्यायुहुदाः अग्ने हविषः जुषाणः इति अववृथमित्यववृथम् अवैष्यन्नित्यवायेष्यन्
जुहुयात् आहुत्येत्याहुत्या येवायेनौ समयति न आर्तिं येति ऋच्छति अध्वर्युः न यजमानः आयुर्दा इत्यायुहुदाः अग्ने हविषः जुषानः घृतप्रतीक इति घृतप्रतीकः घृतयो निरति घृता योनिः येधि घृतं पीत्वा मधुचारो गव्यं पिता इव पुत्रम् अभीति रक्षतात् इमं येति वृश्यते वै एतद् यजमानः अग्निभ्यामित्यग्निभ्याम् यत् येनयोः श्रुतं कृत्येति श्रुतं कृत्य अथ अन्यत्र अववृथमित्यववृथम् अवैतीत्यवायेति आयुर्दा इत्यायुहुदाः अग्ने हविषः जुषानः इति अववृथमित्यववृथम् अवैष्यन्नित्यवायेष्यन् जुहुयात् आहुत्येत्याहुत्या येवायेनो समयति न आर्तिं रेति ऋच्छति यजमानः यत् कुसीदम् अप्रतीतमित्यप्रतीतं मयि येन यमस्य बलिना चरामि इह एव सन् निरवदय इति निः अवदयेतत् एतत् तद् अग्ने अनृणः भवामि विश्वलोपेति विश्वलोप विश्वदावस्येति विश्वदावस्य त्वा आसन् जुहोमि अग्धादित्यग्धा अत् एकः अहुतादित्यहुता अत् एकः समसनादिति समसना अत् एकः ते नः कृण्वन्तो भेषजं सदः सहः वरेण्यम् अयं नः नभसा पुरः सग्स्वान इति स्वानः अभीति रक्षतु गृहाणाम् असमर्त्या इत्यसंवृत्यै बहवः नः गृहाः असन् सः त्वं नः नभसः पदे ऊर्जं नः देहि भद्रया पुनः नः नष्टं येति गृधि पुनः नः रयिं येति गृधि देव सग्स्वानेति संस्वान सहस्रपोषस्येति सहस्रपोषस्य ईशिषे सः नः रास्व अज्ञानिं रायः पोषं सुवीर्यमिति सुवीर्यं संवत्सरीणामिति संवत्सरीणां स्वस्तिम् अग्निः वावा यमः इयं यमी कुसीदं वै एतत् यमस्य यजमानः येति दत्ते यत् ओषधिभिरित्यौषधिभिः वेदिं शृणाति यत् अनुपोष्येत्यनुपोष्य प्रयायादिति प्रायायात् ग्रीवबद्धमिति ग्रीवबद्धं येनम् अमुष्मिन् लोके नेनीयेरन्ने यत् कुसीदम् अप्रतीतमित्यप्रतीतं मयि इति वेति ओषधि इह एव सन् यमं कुसीदं निरवदायेति निः अवदाय अनृणः सुवर्गमिति सुवहाकं लोकं येति यदि मिश्रम् इवाचरेत् अञ्जलिना आसक्तून् प्रदाव्य इति प्रदाव्ये जुहुयात् एषः वै अग्निः वैश्वानरः यत् प्रदाव्य इति प्रदाव्यः सः एव येनं स्वदयति अह्नाम् विधान्यामिति विधान्याम् एकाष्टकायामित्येक अष्टकायाम् अपूपं चतुःशरावमिति चतुःशरावं भक्त्वा प्रातः एतेन कक्षम् उपेति ओषेत् यदि दहति पुण्यसममिति पुण्यसमं भवति यदि न दहति पापसममिति पापसमम् एतेन स्म वै ऋषयः पुरा विज्ञानेनेति विज्ञानेन दीर्घसत्रमिति दीर्घसत्रम् उपेति यन्ति यः वै उपद्रष्टारमित्युपद्रष्टारम् उपश्रोतारमित्युपश्रोतारम् अनुख्यातारमित्यनुख्यातारम् विद्वान् यजते समते अमुष्मिन्ने लोके इष्टापूर्तेनेति इष्टापूर्तेन गच्छते अग्निः वै उपद्रष्टेत्युपद्रष्टा वायुः उपश्रोतेत्युपश्रोता आदित्यः अनुख्यातेत्यनुख्याता तान् यः एवं विद्वान् यजते समिति अमुष्मिन् लोके इष्टापूर्तेनेति इष्टापूर्तेन गच्छते अयं नः नभसा पुरः इति आह अग्निः वै नभसा पुरः अग्निं एवद् आह एतद् मे गोपाय इति सः त्वं नः नभसः पदे इति आह
वायुः वै नभसः पतिः वायुं एव तद् आह एतद् मे गोपाय इति देवासर्गस्फानेति संस्फान इति आह असौ वै आदित्यः देवासर्गस्फान इति संस्फानः आदित्यम् एव तत् आह एतद् मे गोपाय इति श्रेयोपसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्रस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमान् कल्याणः శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని.
तदत्यज्ञवत विकृतं वातजोतोजो अभिरक्षदत्मना प्रजा पुपोषपुरुधा विराजति उदुच्यं जातवेदतं देवं वाहन्ति केतवाः दृशे विश्वाय सूर्यम् येनापावकचक्षस भुरण्यं दञ्जनाौ अनु तं वारुणपश्यति देव्या अध्वर्यो आगतग्रथेन सूर्यत्वचा मध्वा यज्ञग्रथमं जाते तं रत्नताजं वेणच्चोदयच्छित्रं देवानाम् आन इलाभिर्विदते एडदत्तविश्वानादस्य पिता देवजयतो अपयथा युवानो मत्सदानो विश्वं जगादपपित्यमानिषा यदत्त गच्छावित्रगन्नदगाभिसूर्या सर्वं तदिन्द्रदेवते चरणर्विश्वदर्शतोज्योतिष्कृतादिसूर्य दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वैशीर्षण्या प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिरुत्तमाङ्गहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा గుటుగలదాని
Oh